नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रघुवंश महाकाव्यस्य पंचम सर्गस्य प्रश्नोत्तरस्य नवमो भागस्य विषये आलोचनां करिष्यामः। अतः आगच्छन्तु विषयारम्भं कुर्मः। विशिखः इत्यस्यार्थः कः? लोहबाणः। अजः केन गजस्य गंडस्थलं भित्तवान्? विशिखेन अथवा लोहबाणेन। गजस्य गंडस्थलं कः भित्तवान्? अजः। अजः गजस्य कस्मिन् स्थाने विशिखं भित्तवान्? कपोलस्थाने अथवा गंडस्थले। अजस्य बाणभेदात् परं गजः कीदृशं शरीरम् अधरत्? आकाशगामी शरीरम् इत्युक्ते दिव्य शरीरम् अधरत्। यदा गजः नागरूपम् उत्सृष्टवान् तदा के दृष्टवन्तः सैनिकाः? अजोपरि कः कल्पवृक्षस्य पुष्पवृष्टिं कारितवान्? गजः। दशनप्रभाभिः कः अवदत्? गजः। केन प्रभावेण गजः स्वशरीरम् अप्राप्नोत्? अज प्रभावेण। कस्य ग्रीवायां स्थलतारहारः आसीत्? गजस्य। मतंगमुनिः कम् अभिषप्तवान्? प्रियंबदम्। प्रियंबदम् कः अभ्यसपत्? मतंगमुनिः। मतंगमुनिः किमर्थं प्रियंबदम् अभिषप्तवान्? अहंकार कारणात्। मतंगमुनिः प्रियंबदम् कम् अभिशापम् अददात्? त्वं मदमत्तगजा भव इति अभिशापम् अददात्। मतंगजत्वं कः अवाप्तवान्? प्रियंबदः। प्रियंबदः कः गंधर्वपतेः प्रियदर्शनस्य पुत्रः? प्रियदर्शनस्य पुत्रस्य नाम किं? प्रियंबदः। प्रियदर्शनः कः गंधर्वाणां पतिः? गंधर्वाणां पतिः कः? प्रियदर्शनः। अवेहि गंधर्वस्तनूजम् अत्र कर्ता कः? त्वम्। अवलेप इत्यस्यार्थः कः? अहंकारः अथवा गर्वः। प्रियंबदः इत्यत्र कः प्रत्ययः भवति? खच् प्रत्ययः। प्रियंबदवसे खचि इति अनेन सूत्रेण तनूजः शब्दस्यार्थः कः? पुत्रः। सचानुनीतः प्रणतेन पश्चान्मया अत्र सहपदेन कस्य ग्रहणं? प्रियंबदस्य। महर्षिः कथं मृदुताम् अगच्छत्? प्रियंबदस्य प्रणतानुनयेन। कः मतंगम् अनुनयत्?
प्रियंबदः जलस्य प्रकृति का शीतला अथवा शैत्या मुनीनां प्रकृति का शांता जलम कथम उष्णत्वमेति आतपम प्राप्य अथवा सूर्य किरणं प्राप्य मुनीनां स्वभावः कीदृशः शान्तः इक्ष्वाकुवंश प्रभवो कः गजं भेत्स्यति इति मतंगः प्रियंबदम् अब्रवीत् अजः प्रियंबदः कथम स्व अभिशापात् मुक्तिं प्राप्स्यति इति मतंगः अकथयत् इक्ष्वाकुवंशे अजनाम्ना कश्चन कुमारः जन्म प्राप्स्यति यदा सः अजः तब हस्ति शरीरधारिणः गंडस्थलं लोहबाणेन भेत्स्यति तदा त्वं स्वशरीरं प्राप्स्यसि इति मतंगः अवदत् मतंगः प्रियंबदम् अभिशापात् परं किम अकथयत् भवान् मन्निकटे गर्भं प्रदर्शितवान् अतः त्वद्गर्भमहं सोढुम् अशक्तः आसम् इति कारणात् अभिशापं दत्तवान् किन्तु अभिशापं पुनः प्रत्यावर्तयितुं न शक्नोमि किन्तु प्रायश्चितं वदामि यत् यदा राजकुमारः अजः तब मदमत्त गंडप्रदेशं विशिखेन प्रहारं करिष्यति तदा त्वं पुनः स्वगजशरीरं त्यक्त्वा दिव्य प्रियंबद गंधर्व शरीरं प्राप्स्यसि इति। अजः कम सम्मोचितवान् गजं गजं कः मोचितवान् अजः गजः कस्य दर्शनार्थं चिरं प्रार्थितवान् अजस्य वृथा में ही स्यात् स्वपदोपलब्धिः अत्र मे पदेन कस्य ग्रहणं करणीयं प्रियंबदस्य प्रतिप्रियम् इत्यस्यार्थः कः प्रत्युपकारम् सत्ववता इत्यस्यार्थः कः बलवता अथवा शक्तिमता। प्रियंबदस्य अस्त्रं किं भवति सम्मोहनास्त्रं सम्मोहनास्त्रं कस्य भवति प्रियंबदस्य केन अस्त्रेण नारीहिंसा विजयश्च हस्ते भवति सम्मोहनास्त्रेण प्रयोग संहार विभक्त मंत्राः कस्य निकटे आसीत् प्रियंबदस्य सम्मोहनास्त्रस्य विशेषता का यह एतत् अस्त्रं चालयिष्यति तस्य शत्रुनाशः नैव भवति किन्तु बिना कष्टेन विजय प्राप्तिः सुलभा भवति तस्मादुपछन्दयति प्रयोज्य अत्र उपछन्दयति इत्यस्यार्थः कः
प्रार्थयति अथवा संराधयति। ह्रिया इत्यस्यार्थः कः? लज्जा अथवा त्रपा। प्रियंवदं बाण प्रहरन्नपि कः? दयापरः अभवत्। अजाः अद्य एतावत् पर्यन्तं नवमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः दशमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।